आदित्यकवचम् अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप्छन्दः आदित्यो देवता श्रीम्बीजं णीं शक्तिः सूङ्कीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानम् जपाकुसुमसङ्कासम् द्विभुजं पद्महस्तकम् सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनम् माणिक्यरत्नकचित सर्वाभरणभूषितम् सत्तास्वरतवाहं तु मेरुं चैव प्रदक्षिणम् देवासुरवरैर्वन्द्यं गृणिभिः परिसेवितं सुवर्णाभं सूर्यस्य कवचं मुदा गृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्योलोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्दौ ग्रहपतिः पातु भुसौ पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु न भोमणिः द्वादशात्मा कटिं पातु सविता पातु सक्थिनी सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु द्विषां पतिः पादौ दिनमणिः पातु पातु किलं वपुः आदित्यकवचं पुण्यमभेद्यम् सन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थम् ध्यायेदादित्यमण्डलम् स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यम् पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय संरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं प्रदत्तमाधाय च हेमपात्रे प्रशस्तनाधं भगवन् प्रसीदा इति आदित्यकवचं सम्पूर्णम्